महाप्रपंच धर्मस्तम अभिवृद्धियर्चम याचनैस्तवः परात भगव अपवतसदसं सहस्राक्षरे श्रीं विशीर्यशिल्यान मुखाश्वान सुमना भवान् भव विद्यं दरः कपर्धिना विशिल्य बाणवागुम्बुतान् अनेशन् निदलगमसे याते अस्य देवताभ्याय नमो नमः ओम नमो हिरण्यवाहवे शेनान्यदिशाञ्चपदे नमो वृक्षेभ्यो हरिकेशभ्यो पशूनापदे नमो नमः नमः सस्मिङ्गराय त्रिषेमधे पदीनां पदये नमो नमः पप्लिश विद्याधीनानां पदये नमो नमः हरिकेशपवित्रे पुष्टानां पदये भवसहित्वे जगतां पदये नमो नमः रुद्रयतने क्षेत्राणां पदये नमो नमः नमो सुताहन्तये वनानां पदये नमो नमः रोहिताय रोहिताय स्मृते रक्षानपदे नमो नमः मंत्रिणे वाणिज्य रक्षानपदे नमो नमः भवदेव वस्कुदावशने हिनापदे नमो नमः उच्छेद घोषा एकमेव देते निदान छे बैठे हम बोल हां तिरन्ने ना दी गड़पो साइड में उच्छेद हां मेरे को आपका आपका डायरेक्टली कवर से उच्छेद नमः सहमानाय निव्यदीनाभ्यदीनां पदये नमो नमः गोभाय निशंगने स्तेनानां पदये नमो नमः निशंगने ईशदमस्करणां पदये नमो नमः वंचने परिवंचने स्थायिनां पदये नमो नमः निचरवे परिचराय रण्यानां पदये नमो नमः नमो स्मृकाभ्यो जिगागुंसाभ्यो मुष्टतामस्मभ्यनक्तं च प्रकृतिनां पदे उष्णीचरे गिरीचरे क्लिच्चानां पदये समभ्य చెప్పయ్యా వెళ్ళిపోయి అయిచ్చింది श्रेष्ठवते च हरस्वाय च वामनाय च बृहदे च वशे च वृद्धाय समृद्धे च ग्रिय प्रथमाय च आशवे च जिनाशम शीघ्राय च सिद्धाय च नमो ऊर्याय च कल्याय च नमः श्लोकाय च वसन्याय च वन्याय कृष्णाय च नमः श्रवाय च प्रश्रवाय च अशेर शाश्वताय च नमो सुरचने च नमो वर्मणे च नमो बिल्वने च कविचेव श्रोताय च श्रोतसेनाय च असदेवताभ्याय नमो नमः नमो दुन्दुभ्याय च दशपुरुषदूताय च प्रहिताय च नमो निषिद्धशेषमदे च स्वास्तव्याय च वास्तवाय च ओम तत्सं योरावृणीमहे घातं यज्ञपदये दैवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगाद्वेषयन्नं षण्णा अस्ते द्विपदे एषञ्चनेष्पदे सहस्रशीर्षः पुरुषः सहस्राक्षा सहस्रपात् सा भूमिं विश्रुतार्त्वात्यरिष्टदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्छभव्यम् उदामृतत्वशेष्यनः यदन्नेनातिरोहति एतावानस्य महिमातो ध्यायकुच्छपुरुषः पादोऽस्येह भवत्पुनः तदा विश्वन्यग्रामदो शासनानि शनयति तस्मात् विराजय च विराजो अधिपुरुषः